ವಕ್ರತುಂಡ ಮಹಾಕಾಯ ಕೋಟಿ ಸೂರ್ಯ ಸಮಪ್ರಭಾ ನಿರ್ವಿಘ್ನಂ ಕುರು ಮೇ ದೇವ ಸರ್ವಕಾರ್ಯೇಷು ಸರ್ವದಾ. मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण चरणागतं कृष्ण. मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण शरणागतं कृष्ण. मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण शरणागतं कृष्ण. मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण कृष्ण. मुष्टिकासूरचानूरमल्ल मल्लविशारद मधुसूदन. मुष्टिकासूरचानूरमल्ल मल्लविशारद मधुसूदन. मुष्टिकासूरचानूरमल्ल मल्लविशारद कुवलयपीठ मर्दन कलिङ्गनर्तन गोकुलरक्षण सकल सुलक्षण देव. मर्दन कलिङ्गनर्तन गोकुलरक्षण सकल सुलक्षण देव. शिष्ट जनपाल संकल्प कल्प कल्प शतकोटि असमपराभव. शिष्ट जनपाल संकल्प कल्प कल्प शतकोटि असमपराभव. वीर मुनि जन विहार मदन सुकुमार दैत्य संहार.
स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम जनकेश्वर ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम समृतं ब्रह्म भवस्वराम ओम शुभाभ्यां शुभे सोबर मुहूर्ते श्री महाविश्वकर्माज्ञाय प्रवर्तमानस्य श्रीशैलस्य वायुव्य प्रदेशे कृष्णा गोदावरी मध्य प्रदेशे अस्मिन् वर्तमानस्य नवहार्यचान्द्रवादिनप्रवादि षष्ठी संवत्सराणां उपनयन संस्कार महोत्सव निर्विघ्नेन परिसमाप्त्यर्थं श्री कलशस्य शिवपूर्वे दक्षिणे तु हरिस्मृतः वेदास्तु पश्चिमे भागे चोदीत्यां भगवास्थितः भास्करस्तद्वभागे तु मध्ये ब्रह्मगणस्मृतः क्षोतसागरा सर्वे नदी नदा समन्विताः भगवाक्याश्च वेदाः कलशां वसुमते सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु पूजार्थं गंगाय सरस्वती पुण्यतीर्थानि कलशेन कलशोदकेन देवतयोः वाक्यं समर्पयामि साचमनीयं समर्पयामि ओम श्री महानीलचरति ओम आप इष्टामय भवत्तान उच्चततात्र महेरणाय चक्षुषे भवस्य मदमोर्सः तस्य भाजे देहं सिद्धेर्मातः तस्मात् नमो यस्यै तातेन मोरं यज्ञापवेदार्थमक्षतां समर्पयामि ओम गन्धर्वारान्द्रांशाग्रास्तीर्मो धूपमाग्रापयामि साचन्द्रोस्तु मुक्तमन्दिना योस्तं प्रहामङ्गलं दीपं त्रैलोक्यपुराप भक्त्यादीपं प्रयच्छामि यज्ञाय आतं यज्ञपतये दैवी स्वस्तिरस्तुः स्वस्तिर्मानुषेभ्यः मोक्तं जगातु भेषजं सिन्हास्वस्तिपदे चतुष्पदे ओम श्री महागणाधिपत्यवतापि निल्चलति ओम भूर्भुवस्सुवतस्सर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहा देवदेवानिं समर्पयामि विधानमस्य हस्तां समर्पयामि कर्पूर आनन्द नीराजनं दर्शयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके एकदेवाय नमानायस्तेजो ददाति साम्राज्यं भोजं स्वाराज्यं वैराज्यं पारमेष्ठिराज्यं सुमङ्गल्यं सततं ओम दीर्घमायुः नमः पार्वतीपते हर हर महादेव शंभो हर श्रीमद्रमारमण गोविन्दो जय बोलो गणेश महाराज की ओम श्रीमन्महाधाता पुरस्ताद्यमुदा जहार तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष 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 श्री महागणाधिपतये नमः सुवर्णदेव वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः बालाय नमः कलविक्रणाय नमः बलविक्रणाय नमः बलाय नमः बलप्रमदनाय नमः विश्वज्ञ ब्रह्मदेवताम् आवाहयामि स्थापयामि पूजयामि सारिक सनातनहं सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः समुद्राय वैनाय सिन्धूनां पतये नमः नदीनागं सर्वासां पित्रेयो हता विश्वकर्मणे विश्वाहमच्च ओम समुद्राय वैनाय सिन्धूनां पतये नदीनागं नमः सर्वासावित्रे ज्योता विश्वकर्मणे स्वाहामत्यकमपि ओम शिवापस्सन्त सोमनस्तमस्तु अक्षतं चारिष्टं चास्तस्य पद्यस्वापस्सन्तु सोमनस्तमस्तु अक्षतं चारिष्टं चास्पान्तु ओम तद्वारान्तरादर्शां नित्यपुष्टां करेशने विश्वरेगं सर्वभूतानां तारिलोकमये श्रियम् ओम श्री शिवारोहतु श्रीहरराजपुण्डरीकालीन समुद्रस्य गृहामि पुष्पाणि पान्तो सौमङ्गल्यं चास्तद्वस्त्रे समस्तो
अवधार्य मया समर्पितां परिषत् दक्षिण स्वीकृत्वा मम कनिष्ठ कुमारस्य जन्म प्रभृति उपनयन पर्यन्तं मध्ये सम्भावितानां पापानां वर्ण असवर्ण धात्री जनयित्री स्तन्यपान निजस्तन्यपान सजातीय विजातीय क्रीडासल्लापनादि तत्काल दोष परिहारार्थम् उत्तरोत्तर ब्रह्माश्रमाधिकार योग्यता फल सिद्ध्यर्थं परम पवित्र उपनयन संस्कार महोत्सव समयेन परिषत् दक्षिण स्वीकृत्वा ओम श्री महामहान्कुटि कुमारस्य उपनयनाधिकार सिद्धिरस्तु कुमारस्य उपनयनाधिकार सिद्धिरस्तु। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्द अद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गणेशं भजेम। जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। रजो योगतो ब्रह्मरूपं श्रुतिज्ञं सदा कार्यसक्तं हृदा चिन्त्यरूपम् जगत्कारणं सर्वविद्यानिदानं परब्रह्मरूपं गणेशं नतास्म। सदा सत्ययोग्यं मुदा क्रीडमानं सुरारेन् हरन्तं जगत्पालयन्तम् अनेकावतारं निजज्ञानहारं सदा विश्वरूपं गणेशं नमामः। योगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं ज्ञानहेतुम् अनेकागमै स्वं जनं बोधयन्तं सदा सर्वरूपं गणेशं नमामः।
కాలము ఏకైక ఆశీస్సులు ప్రార్థన ఈ యొక్క కుమారుని ఉపనయన సంస్కార మహోత్సవ కాలమును ఏకైంచి ఆశీస్సులు కురిపించ ప్రార్థన కాలమును ఏకైంచి ఆశీస్సులు కురిపించ ప్రార్థన హే మాతృ పితామహి ప్రపితామహి బుద్ధ పితామహి దేవతలారా మా యొక్క కుమారుని ఉపనయన సంస్కార మహోత్సవ ప్రారంభం ఏకైంచి दिनेशांशु सन्तापहारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः प्रकाशस्वरूपं नमो वायुरूपं विकारादिहेतुं कलाधारभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः प्रधानस्वरूपं महत्तत्त्वरूपं दराचारिरूपं दिगीशादिरूपम् असत्सत्स्वरूपम् తెరిపించుకోవటం కోసం ఉపాంట్య సమీపమునకు నైలమంటే కొనిపోవటాన్ని అర్థం అని చెప్పాను కాబట్టి గురువు గారి సమీపానికి తీసుకొని వెళ్తాం అనమాట. ఈ రోజున ఈ యొక్క మంచి ముహూర్తం చూసుకొని ఆ మంచి ముహూర్తంలో ఈ ఉపనయన సంస్కారం చేసుకోవాలన్నమాట. ఈ ఉపనయన సంస్కారం అనేది ఏంటంటే ఒక బ్రాహ్మణుడికి క్షత్రుడికి ఉంటుందన్నమాట. బ్రాహ్మణ క్షత్రియ వైశ్య జాతి వాళ్ళకి ఉంటుందన్నమాట. ఇది ఉంటున్నప్పుడు ఈ యొక్క యజ్ఞోపవీతాన్ని ఎందుకు చేసుకుంటాం మనం అంటే 3 గుళ్ళు కలిగినటువంటి ఒక పోగు కలిగిన యజ్ఞోపవీతాన్ని జన్మ చేస్తాం. ఎందుకు వేసుకుంటామంటే యజ్ఞ నిర్వహణార్థం మనం చేసే ప్రతి పని కూడా యజ్ఞంతో సమానం అన్నమాట. అయితే మీరు ఏమి యజ్ఞం సాధించడం కోసం వేసుకుంటున్నారు తెలియమంటే విద్య అన్నటువంటి యజ్ఞాన్ని సాధించడం కోసం ఒక ముడి కలిగినటువంటి 3 పోగుల యజ్ఞోపవీతాన్ని మీరు ధరింపజేస్తాం. అందుకు కాబట్టి ఇది మంచి శుభముహూర్తం చూసుకొని ప్రాతకాలం లేచి చక్కగా స్నాన సంధ్యలు ముగించుకొని ఈ యొక్క వ్రత విధానం అంటే ఈ యొక్క ఉపనయన సంస్కారం చేసుకుంటానికి మనసులో ధ్యానం చేసుకొని ఇంట్లో చక్కగా అఖండ జ్యోతిని వెలిగించుకొని ఇక్కడికి వచ్చి కూర్చొని ఈ యొక్క కార్యక్రమం నిర్వహిస్తారు. हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीश मुखपङ्कज पद्मबन्धो श्रीशादिदेव गणपूजित पादपद्मा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेव सुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदु पङ्कज मञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीत कीर्ते
नित्यप्रदान परिपूरित भद्रकाम श्रुत्यागम प्रणववाच्य निजस्वरूप वल्लीसनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल चापादिशस्त्र परिमण्डित दिव्यपाणे श्रीकुण्डलीशधर तुण्डशिखीन्द्रवाह वल्लीसनाथ मम देहि करावलम्बम् देवाधिदेव रथमण्डलमध्यवेद्य देवेन्द्रपीडनकरं मृडचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमान वल्लीसनाथ मम देहि करावलम्बम् हारादिरत्न मणियुक्त किरीटहार केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारक जयामरवृन्दवन्द्य वल्लीसनाथ मम देहि पञ्चाक्षरादि मनुमन्त्रितगागतो ये पञ्चामृतैर्प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्तपरासनाथ वल्लीसनाथ मम देहि करावलम्बम् श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकर अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गव ऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनारायणो देवता श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः अथ करन्यासः नारायणपरं ज्योतिरिति अङ्गुष्ठाभ्यां नमः नारायणपरं ब्रह्मेति तर्जनीभ्यां नमः नारायणपरो
करपृष्ठाभ्यां नमः एवं हृदयाभिन्यासम् अथ ध्यानम् श्रीमन्नारायणो ज्योतिरात्मा नारायण परः नारायण परं ब्रह्म नारायण नमोऽस्तुते नारायण परो देवो दाता नारायण परः नारायण परो ध्याता नारायण नमोऽस्तुते नारायण परं नाम ध्याता नारायण परः नारायण परो धर्मो नारायण नमोऽस्तुते नारायण परो बोधो रत्नैकल्पितमासनं हिमजले स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम् सौवर्णेन वरत्नखण्डरचिते पात्रे घृतं पायसम् भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणति स्तुतिर्बहुविधा एतत् समस्तं मया सङ्कल्पेन समर्पितं तव विभो
पूजां गृहाण प्रभो आत्मा त्वं गिरिजामति सहचरा प्राणा शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चार पदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो जय जय करुणाब्धे श्रीमहादेव शम्भो श्रीमहादेव शम्भो श्रीमहादेव शम्भो श्रीमहादेव शम्भो रणक्षुद्रघण्टानिनादाभिरामं चलत्ताण्डवो दण्डवत् पद्मतालं लसत्तुन्दिलाङ्गोपरिज्ञानहारं गणाधीशमीशानसूनुं तमीडे त्वरित्वं सवीणालयो नासिवक्त्रं स्फुरच्चुण्डदण्डोलसत्तीजपूरं गलत्तर्पसौगन्ध्यलोलालिपालं गणाधीशमीशानसूनुं तमीडे प्रकाशज्जपारक्तरत्नप्रसून प्रवालप्रभातारुण ज्योतिरेकं प्रलम्बोदरं वक्रतुण्डैकदन्तं गणाधीशमीशानसूनुं तमीडे विचित्रस्फुरद्रत्नमाला किरीटं किरीटोल्लसच्चन्द्ररेखा विभूषं विभूषैकभूषं भवत्वं सहेतुं गणाधीशमीशानसूनुं तमीडे उदञ्चत्भुजावल्लरी दृश्यमूलो जरत्प्रूलता विभ्रमप्राजदक्षं मरुत्सुन्दरी चामरैः सेव्यमानं गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारं कृपाकोमलोदारलीला
ईशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यं परं पारमोङ्कारमाज्ञाय गर्भं वदन्ति प्रगल्भं पुराणं तमीडे चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रे च हर्त्रे च तुभ्यं नमोऽनन्तलीलाय कैवल्यवासे नमो विश्वबीजप्रसीदेश सूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा आकाशस्याधिपो विष्णुः अग्निश्चैव महेश्वरी
सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा आकाशस्याधिपो विष्णुः अग्निश्चैव महेश्वरी वायो सूर्यक्षितेरिषः जीवनस्य गणाधिपः आकाशस्याधिपो विष्णुः अग्निश्चैव महेश्वरी वायो सूर्यक्षितेरिषः जीवनस्य गणाधिपः వసంత కలిసినదిగా కోరుతున్నాను. ఏమండి రావు గారు మీరు కాశీయాత్ర కార్యక్రమం వచ్చి నా సహోదరిని వివాహమాడ శాసం కాబట్టి వాళ్ళ అమ్మాయికి వివాహం చేస్తామంటున్నారు కాబట్టి వివాహం చేసుకుని గృహస్థాశ్రమ ప్రమాణ స్వీకరిస్తారా బ్రహ్మచర్య దీక్ష కాశీయాత్ర ఏమండి బాబు గారు మీరు కాశీయాత్ర మా ఇంటికి వచ్చి మా సహోదరిని పరిణయమాడ ప్రార్థన రెండోసారి వెళ్తున్నారండి సార్ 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 ఏ శాసం ఇటు అంటే తోడు ముందురా వచ్చి మా సహోదరిని పరిణయమాడ ప్రార్థన తథాస్తు అని ఆಯ್ತಾ మెల్లిగా एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तन्नो दन्ति प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो बुद्धि प्रचोदयात् तन्नो बुद्धि प्रचोदयात् एकदन्ताय विद्महे
पङ्कजपद्मबन्धो श्रीशादिदेव गणपूजितपादपद्मा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेवसुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कजमञ्जुपाद देवर्षि नारद मुनीन्द्रसुगीतकीर्ते वल्लीसनाथ मम देहि करावलम्बम् नित्यानदान निरताखिलरोगहारिन् भाग्यप्रदान परिपूरितभक्तकाम श्रुत्यागम प्रणववाच्य निजस्वरूप वल्लीसनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल चापादिशस्त्र परिमण्डित दिव्यपाणे श्रीकुण्डलीशधर तुण्डशिखीन्द्रवाह वल्लीसनाथ मम देहि करावलम्बम् देवाधिदेव राधा मानस राग सुगन्ध कृष्ण गोविन्द गोपी यौवन पुष्पमिलिन्द लीला मकरन्द श्री वृन्दावन मोहन मुरली रवळी रसकन्द रारा गोकुल नन्द मुकुन्द रारा करिवरद राधा मानस राग सुगन्ध कृष्ण गोविन्द गोपी यौवन पुष्पमिलिन्द लीला मकरन्द
రాగసుగంధ కృష్ణ గోవింద గోపీ యౌవన పుష్పమిళింద లీలా మకరంద